అందరికీ నమస్కారం. శ్రీ విష్ణు రూపాయ నమః శివాయ. అస్తవ్యస్తమైన ప్రపంచంలో మీరు అంతర్గత శాంతిని మరియు సామరస్యాన్ని కోరుకుంటున్నారా? విష్ణు సహస్రనామం యొక్క పరివర్తన శక్తిని కనుగొనండి. ఇది మీ మనస్సును శాంతిపరిచి, మీ ఆత్మను ఉద్ధరించి మరియు మీ జీవితానికి ప్రశాంతతను తీసుకొచ్చే సామర్థ్యం కలిగిన పవిత్ర మంత్రం. ఈ విష్ణు సహస్రనామ స్తోత్రాన్ని భీష్ముడు శ్రీకృష్ణుని సమక్షంలో ధర్మరాజుకి ఉపదేశించాడు. ఓం శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతయే. యస్య ద్విరదవక్త్రాద్యాః పారిషద్యః పరశతం విఘ్నం నిఘ్నంతి సతతం విశ్వక్సేనం తమాశ్రయే. వ్యాసం వసిష్ఠనప్తారం శక్तेः पौत्रमकल्मषं पराशरात्मजं वन्दे सिकतातं तपोनिधिं. व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः. अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे. यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते. नमस्तस्मै विष्णवे प्रभविष्णवे. ॐ नमो विष्णवे प्रभविष्णवे. श्रीवैशम्पायनं वाचा श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः. युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषिता. युधिष्ठिरुवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमर्चन्तः प्राप्नुयुत्मानवाशुभम्. को धर्मः सर्वधर्माणां भवतः परमो मतः. किं जपन्मुच्यते जन्तुर्जन्मसंसारबन्धनात्. श्रीभीष्मोवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः. तमेव चार्चयन्नित्यं भक्त्या पुरुषमव्ययम्. ध्यायन् स्तुवन्नमस्यन् च यजमानस्तमेव च. अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखादिगो भवेत्. ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्. एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः. यद्भक्त्या पुण्डरीकाक्षं तवैरर्चेन्नरः सदा. परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणम्. पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यव्ययः पिता. यतः सर्वाणि भूतानि भवन्त्यादि युगागमे यस्मिन् च प्रलयं यान्ति पुनरेव युगक्षये. तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णुर्नाम सहस्रं मे
शृणु पापभयापहं यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषीणां सहस्रस्य वेदव्यासो महामुनिः छन्दोनुष्टुप् तथा देवो भगवान् देवकीसुतः अमृतांशुद्भवो बीजं शक्तिः देवकीनन्दनः त्रिसामा हृदयं तस्य शान्त्यर्थे विनियुज्यते विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यानाम् अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतांशुद्भवो भानुरिति बीजं देवकीनन्दनषष्ठेति शक्तिः उद्भवक्षोभनो देव इति परमो मन्त्रः शङ्खवृन्नन्दकी चक्रीति कीलकं शार्गधन्वागदाधर इत्यस्त्रं रदाङ्गपाणिरक्षोभ्या इति नेत्रं त्रिसामः सामगः सामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुः सुदर्शनः काल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानं श्रीमहाविष्णुप्रीत्यर्थे सहस्रनामजपे पारायणे विनियोगः ध्यानं क्षीरोधन्वत्प्रदेशे शुचिमणिविलसत्सैकते मौक्तिकानां मालाक्लिप्तासनस्थः स्फटिकमणिनिभै मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रै उपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्देन पुनीयादरे नलिनगदाशङ्खपाणिर्मुकुन्दः भुक्पादौ यस्य नाभिर्वियदसुरनिलश्चन्द्र सूर्यौ च नेत्रे कर्णावाशः शिरोद्यौर्मुखमपि दहन यस्य वास्तेयमब्धिः अन्तस्तं यस्य विश्वं सुरनरखगो भोगि गन्धर्वदैत्यैः चित्रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि ॐ नमो भगवते वासुदेवाय शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौसेयवासं श्रीवत्साङ्कं कौस्तुभोर्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं नमः समस्तभूतानां आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरोहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं
नमामि विष्णुं शिरसा चतुर्भुजं छायायां पारिजातस्य हेमसिंहासनोपरि आसीनामम्बुदस्याममायताक्षमलङ्कृतं चन्द्रानयं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाद्यां सहितं कृष्णमाश्रये। हरिः ओम्। विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानः पुरुषेश्वरा नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः शर्वः शिवः स्थानो भूतादिर्निधिरव्ययः सम्भवो भावनो वर्ता प्रभवः प्रभुरेश्वरः स्वयंभू शम्भुरादित्यः पुष्कराक्षो महासनः अनादिनिधनो दाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो मरप्रभुः विश्वकर्मा मनस्वष्टा स्तविष्टा स्तविरो ध्रुवः अग्राह्य शाश्वतो कृष्णो लोहिताक्षप्रतर्दनः प्रभूतस्त्रिककुद्दाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्शः कृतज्ञः कृतिरात्मवान् सुरेशः श्रवणं शर्म विश्वरेतः प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धा सिद्धिसर्वादिरच्युतः वृषा कपिरमेयात्मा सर्वयोगविनिश्रितः वसुर्वसुमनः सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा भभ्रो विश्वयोनिः शुचिश्रवः अमृतः शाश्वतस्थाणो वरारोहो महातपः सर्वगः सर्वविद्वानो विश्वक्सेनो जनार्दनः वेदो वेदविदं व्यङ्गो वेदांगो वेदविकविः लोकाध्यक्षासुराध्यक्षो धर्माध्यक्षाः कृताकृतः चतुरात्मा चतुर्व्यूह चतुर्द्रंष्ट चतुर्भुजः ब्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशु रमोघः शुचिरूर्जितः अतीन्द्रासङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेदो वैद्य सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देशवपुः श्रीमान् नमेयात्मा महादितृक् महेश्वासो महीभर्ता श्रीनिवासा सताङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनोहंसः सुवर्णो भुजगोत्तमः हिरण्यनाभः सुतपा पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहा सन्दाता सन्धिमान् स्थिरः अजो दुर्मर्शनः शास्ता विश्रुतात्मा सुरारिः गुरुद्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषस्रग्वी वाचस्पतिरुदारतिः अग्रणी ग्रामणि श्रीमान्
न्यायो नीतसमीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो निवृतात्मा संवृद्धा संप्रमर्दनः अहः संवक्तरो वह्निर् अनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वदृग्विश्वभुग्विभुः सत्कर्ता सत्कृतः साधुर्जह्निर्नारायणो नरः असंख्ययो प्रमेयात्मा विशिष्टाशिष्टकृच्छुचिः सिद्धार्थ सिद्धसङ्कल्प सिद्धिदा सिद्धिसाधनः वृषा हि वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपा सिपिविष्टप्रकाशनः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः रुद्धः स्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्कराद्युतिः अमृतांशुद्भवो भानुः शशिबिन्दुः सुरेश्वरः औषधं जगतः सेतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथ पवनापावनो नलः कामः कामकृत्कान्ता कामः कामप्रदप्रभुः युगादिकृद्युगावर्तो नैकमायो महाशनः अदृश्योर्व्यक्तरूपश्च सहस्रजिदनन्दजित् इष्टो विशिष्टशिष्टेष्ठ शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महिर्धरः अच्युतः प्रदितः प्राणः प्राणदो वासवानुजः अपां निधिरधिष्ठान अप्रमत्तः प्रतिष्ठितः स्कन्दस्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुर् आदिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः शौरिजनेश्वरः अनुकूलः शतावर्तः पद्मे पद्मनिवेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरवृत् महर्दिवृद्धो वृद्धात्मा महाक्षो गरुडध्वजा अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेदवानमिताशनः उद्भवक्षोभनो देवा श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहा व्यवसाय व्यवस्थानः संस्थानः स्थानदो ध्रुवः परर्धि परमस्पष्टा तुष्टपुष्टसुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयोनयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठपुरुषप्राण प्राणदप्रणवपृदुः हिरण्यगर्भः शत्रुज्ञा व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः कालः परमेष्टि परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तवरस्तानुं प्रमाणं बीजमव्ययम् अर्धो नर्धो महाकोशो महाभागो महाधनः अनिर्विन्नस्तविष्णोद्भुतधर्मयुपो महामकः नक्षत्रन्नेमि नक्षत्रे क्षमक्षामसमीहनः यज्ञायुज्यो महेज्यश्च क्रतुसत्रं सताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुव्रतः सुमुखः सूक्ष्मा सुघोषः सुखदः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः स्ववसो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भोदनीश्वरः धर्मगुद्धर्मकृद्धर्मी सदतक्षरमक्षरम् अविज्ञातसहस्रांशुर्विधाता कृतलक्षणः गवस्तिनेमिः सत्त्वस्ता
सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्या पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपोऽनृतपस्तोमः पुरुसत्तमः विनयोजय सत्यसन्धो दाशार्हा सात्वतं पतिः जीवो विनयतः साक्षी मुकुन्दो मितविक्रमः अम्बो निधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महार्हस्वभाव्यो जितामित्रप्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत् महावराहो गोविन्द सुषेणः कनकाङ्गदी गुह्यो गविरो गहनो गुप्तश्चक्रगदाधरां वेदस्वाङ्गोजितकृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वाखण्डपरशुद्धारुणो द्रविणप्रदः दिवक्स्पृक् सर्वदृग्व्यासो वाचस्पतिरयो निजः त्रिसामः सामगः सामा निर्वाणं भेषजं भिषक् सन्न्यासकृच्छमः शान्तो निष्ठा शान्तिपरायणं शुभाङ्गः शान्तिदः षष्ठा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृतात्मा संक्षेप्ताक्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासा श्रीपति श्रीमताम्बरः श्रीधः श्रीशः श्रीनिवास श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेया श्रीमान् लोकत्रयाश्रयः स्वक्षः स्वङ्गशतानन्दो नन्दिर्ज्योतिर्जनेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिचिन्नसंशयः उदीर्णः सर्वतपचक्षुर् अनिशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः कालनेमिनिहावीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशवः केशिहा हरिः कामदेवः कामपाल कामीकान्तकृतागमः अनिर्देश्य वपुर्विष्णुर्वीरोऽनन्तो धनुञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्मा ब्रह्मविवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रिया महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णा पुरयिता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तिर्धकरो वसुरेता वसुप्रदः वसुप्रदो वामदेवो वसुर्वसुमनाहविः सद्गतिः सत्कृतिः सत्ता सद्भूति सत्परायणा शूरसेनो यदुश्रेष्ठा सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृष्टो दुर्धरोधापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिः अव्यक्तः शतमूर्तिः शताननः येकोनैकस्तवः कः किं यतत्पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो
वराङ्गश्चन्दनाङ्गदी वीरः विषमः शून्य घृताशीरचलच्छलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृत् सुमेधा मेधजो धन्यः सत्यमेधादरादरः तेजो वृषः द्युतिधरः सर्वशस्त्रभृताम्बरः प्रगहो निग्रहो व्याघ्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहु चतुर्व्यूहा चतुर्व्रतिः चतुरात्मा चतुर्भावा चतुर्वेदविवेकपात् समावर्तो निवृतात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसाराङ्घः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभा सुलोचनः अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्य सर्वभागीश्वरेश्वरः महाहृदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्द पर्जन्य पावनो नीलः अमृतांशोऽमृतवपु सर्वज्ञ सर्वतोमुखः सुलभः सुव्रतः सिद्ध शत्रुजिच्छत्रुतापनः न्यग्रोधोदुम्बरो स्वत्ता चानुरान्दानिषूदनः सहस्रार्ची सप्तजिह्वा सप्तैरा सप्तवाहनः अमूर्तिरनभूचिन्त्यो भयकृद्भयनाशना अनिर्भुः अत्कृशः स्थूलो गुणभृन्निर्गुणो महान् अधृतस्वधृतस्वास्यः राघवंशो वंशवर्धना भारभृत्कथितो योगी योगीशः सर्वकामदः आश्रमश्रमणक्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता अपराजिता सर्वसहो नियन्ता नियमो यमः सत्यवान् सात्विकः सत्यधर्मपरायणः अभिप्रियप्रियर्वोः प्रियकृत्प्रीतिवर्धनः विहाय सगतिर्ज्योतिः सुरुचिर्हतभुग्विभुः रविर्विरोचनः सूर्य सवितारविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः सनत्सनातनतमः कपिलः कपिरव्ययः स्वस्तिधा स्वस्ति कृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरौद्र कुण्डलीचक्री विक्रम्यूर्जितशासनः शब्दातिगः शब्दसः शिशिरः शर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणक्षमिनाम्बरः विद्वत्तमो वितभया पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशना वीरः रक्षणः सन्तो जीवनः पर्यवसिता अनन्तरूपो मनन्त श्रीर्जितमन्यो भयापः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जन्म जन्मार्धिर्भीमो भीमपराक्रमः आधारनिलयो दाता पुष्पः सा प्रजागरः उद्वगः सत्पथाचार प्राणदप्रणवप्पनः प्रमाणं प्राणनिलया प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युजरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञकृत्यग्नि यज्ञभुक् यज्ञसाधनः यज्ञान्तकृत् यज्ञगुह्यम् अन्नमन्नद एव च आत्मयोनिः स्वयं जातो वैखानः सामगायनः देवकीनन्दनः स्रष्टा शिक्तिशापापनाशनः शङ्खबृन्नन्दकी चक्री
शार्गधन्वा गदाधर प्रदाङ्गपाणि रक्षोभ्यो सर्वप्रहरणायुधा श्रीसर्वप्रहरणायुध ॐ नमः इति वनमाली गदीशाङ्गी शङ्के चक्रे च नन्दिके श्रीमन्नारायणो विष्णु वासुदेवोऽभिरक्षतु श्रीवासुदेवोऽभिरक्षतु ॐ नमः इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानाम् अशेषेण प्रकीर्तितं य इदं शृणुयात् नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः वेदान्तवो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धः स्यात् शूद्रः सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्मम् अर्थार्थी चार्थमाप्नुयात् कामानवाप्नुयात् कामे प्रजार्ति प्राप्नुयात् प्रजां भक्तिमान् यः सदोत्तमा शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यश प्राप्नोति विपुलं याति प्राधान्यमेव च अचरां श्रियमाप्नोति श्रेय प्राप्नोत्यनुत्तमं न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगोद्युतिमान् बलरूपा गुणान्वितः रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्नापदः दुर्गान्यतितरत्यासु पुरुषोत्तमः स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनं न वासुदेव भक्तानाम् अशुद्धं विद्यते क्वचित् जन्म मृत्युजरा व्याधि भयं नैवोपजायते इमं स्तवमधीयान श्रद्धा भक्तिसमान्वितः यज्ञेतात्मसुखशान्ति श्रीधुतिस्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो नाशुभा मतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे धौसचन्द्रार्कनक्षत्रा कं दिशो भूर्महोदधि वासुदेवस्य वीर्येण विद्रुतानि महात्मनः ससुरासुरगन्धर्वं सयक्षोरगराक्षसं जगद्वशे वर्ततेदं कृष्णस्यास्य चराचरम् इन्द्रियाणि मनोबुद्धि सत्वं तेजो बलं धृतिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानामाचारः प्रथमं परिकल्पते आचारप्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि दातवः जङ्गमां जङ्गमं छेदं जगन्नारायणोद्भवं योगो ज्ञानं तथा साङ्ख्यं विद्या शिल्पादिकर्म च वेदः शास्त्राणि विज्ञानमेतत् सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथग्भूत्यान्यनेकशः त्रिलोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुगव्ययः इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितं पठेद्या इच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभुमव्ययं भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवं ॐ नमः इति अर्जुन उवाच पद्मपत्रविशालाक्ष पद्मनाभसुरोत्तमः भक्तानामनुरक्तानां त्राता भवजनार्दन श्रीभगवानुवाच यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एव न संशयः ॐ नमः इति व्यासुवाच वासनाद्वासुदेवस्य
వాసితం భువనత్రయం సర్వభూతనివాసోసి వాసుదేవ నమోస్తుతే శ్రీవాసుదేవ నమోస్తుతే ఓం నమ ఇతి. పార్వత్యువాచ येनोपायेन लघुना विष्णोर्नाम सहस्रकं पठ्यते पंडितैर्नित्यं श्रोतुमिच्छाम्यहं प्रभो. ईश्वरोवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने. श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने. श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने. श्रीराम नाम वरानने ओं नम इति. ब्रह्मोवाच नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्ष शिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः. श्रीसहस्रकोटियुगधारिणे नमो ओं नम इति. संजय उवाच यत्र योगीश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिर्ध्रुवा नीतिर्मतिर्मम. श्रीभगवानुवाच अनन्या चिन्तयन्तो मां योजना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं महाम्यहम्. परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे. आर्ताविशन्नासिदिलाक्षभीता घोरेषु च व्याधिषु वर्तमानः संकीर्त्य नारायण शब्दमात्रं विमुक्तदुःखा सुखिनो भवन्तु. कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि. क्षमा प्रार्थना. यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देवा नारायण नमोऽस्तुते. विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चितिरिक्तानि क्षमस्व पुरुषोत्तमा. इति श्रीमहाभारते शतसाहस्रिकायां संहितायां वैयासिक्याम् अनुशासन पर्वान्तर्गत आनुशासनिकपर्वणि मोक्षधर्मे भीष्मयुधिष्ठिर संवादे श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रं नामैकोनपञ्चशताधिकशततमोऽध्यायः. श्रीविष्णुसहस्रनामस्तोत्रं समाप्तम्. ओं तत्सत्. सर्वं శ్రీకృష్ణార్పణమస్తు. నమో నారాయణాయ. విష్ణు సహస్రనామాన్ని రోజు విన్నా లేదా పఠించినా జాతక దోషాలన్నీ తొలగిపోతాయి. ఈ సహస్రనామాన్ని వినినంత మాత్రాన పాపాలు తొలగిపోయి పుణ్యం చేకూరుతుంది. ప్రతిరోజు ఈ విష్ణు సహస్రనామాన్ని భక్తితో విందాం. ఆధ్యాత్మికతని మనం పెంచుకుందాం. ఈ వీడియో నచ్చిందా? అయితే లైక్ చేయండి. మీ కుటుంబ సభ్యులతో మరియు బంధువులతో షేర్ చేయండి. ఇలాంటి స్తోత్రాల కోసం ఛానల్ని సబ్స్క్రైబ్ చేయండి.